लिनक्स फाइल सिस्टम विषये स्पोकन ट्यूटोरियल मध्ये स्वागतम्। अहम् उबुन्तु 10.04 उपयुञ्जे। वयम् आशास्महे यत् आदेशानां प्राथमिकसंकल्पनां तथैव लिनक्स प्रणाल्याः आरम्भः कथं करणीयः इति भवान् जानाति। यदि रुचिमन्तः भवन्तः तर्हि अस्मिन् जालपुटे अन्यस्मिन् अपि स्पोकन ट्यूटोरियल मध्ये इदं ज्ञानम् उपलभ्यमस्ति। अपि च जानातु यत् लिनक्स अक्षरसंवेद्यम् अस्ति। पाठेऽस्मिन् विशेषत्वेन अनुक्ताः सर्वे आदेशाः लघु अक्षरैः टङ्किताः सन्ति। लिनक्स मध्ये प्रायः सर्वं सञ्चिकारूपं भवति। तर्हि का नाम सञ्चिका? व्यवहारे वयं जानीमः यत् सञ्चिका नाम सा यस्याम् अस्माकं पत्राणि सामग्रीः च वयं सङ्गृह्णीमः। तथैव लिनक्स मध्ये सञ्चिका सामग्री संग्राहिका भवति। अन्यच्च किं नाम सन्धारिका? सन्धारिका इत्युक्ते सञ्चिकानाम् उपसन्धारिकाणां च संग्रह इति वक्तुं शक्यम्। सन्धारिका सञ्चिकाः व्यवस्थापयितुं साहाय्यं करोति। विंडोज मध्ये यत् धारिका इति उच्यते तादृशम् एव इदम्। अनेन भिन्न उपयोक्तॄणां स्वस्य सन्धारिकाः सञ्चिकाः च भवितुम् अर्हन्ति याः अन्ये द्रष्टुं परिवर्तयितुं वा न शक्नुयुः। अपि च यदि सन्धारिकाः न भवेयुः तर्हि प्रणाल्यां विद्यमानानां सर्वसञ्चिकानां भिन्ननामानि आवश्यकानि स्युः यानि व्यवस्थापयितुं कष्टकरं भवेत्। यद्यपि सन्धारिकाणां सञ्चिकानां च इमाः व्याख्याः सामान्यतः अवगन्तुं समीचीनाः सन्ति तथापि ताः सम्पूर्णतः यथार्थाः न सन्ति। सञ्चिकायाः एकं नाम भवति, कतिचन धर्माः भवन्ति अथवा प्रशासकीय सूच्यांशः भवति। इत्युक्ते सञ्चिकायाः रचना परिवर्तन दिनाङ्कः तदनुमतिश्च। सञ्चिकाविन्यासे आइनोड नाम एकः विशिष्टः सामग्रीखण्डः भवति यस्मिन् धर्माः रक्षिताः भवन्ति। तथैव सञ्चिकायाः दैर्घ्यं, डिस्क मध्ये संग्रहणस्थानं च इत्यस्य ज्ञानं समाविष्टं भवति। सञ्चिकायाः विन्यासः आइनोड क्रमाङ्कम् उपयुङ्क्ते। अस्माकं सारल्यार्थं धारिकाविन्यासः सञ्चिकायाः नामकरणमात्रं करोति, यतः दीर्घक्रमाङ्कस्य स्मरणापेक्षया नाम्नां स्मरणं सुकरं भवति। वस्तुतः सन्धारिका अन्यसञ्चिकाः न रक्षति, अपि तु सा स्वयमेव एका सञ्चिका अस्ति या आइनोड क्रमाङ्कान् अन्यसञ्चिकानां नामानि च सन्धारयति। एतच्च तस्याः अतिसरलव्याख्यायाः विरोधी भाति। वस्तुतः लिनक्स मध्ये सञ्चिकायाः प्रकारत्रयमस्ति। नियतसञ्चिका, सामान्यसञ्चिका वा। एषा केवलम् अक्षरयुतां सामग्रीं धारयति। सन्धारिका इदं पूर्वतन अवसर्पिण्यां दृष्टपूर्वम्। डिवाइस फाइल्स लिनक्स मध्ये सर्वाणि यन्त्रांश उपकरणानि, आनुषाङ्गिक उपकरणानि च सञ्चिकारूपेण प्रदर्श्यन्ते। लिनक्स मध्ये सीडी, हार्ड डिस्क, यूएसबी स्टिक च इति प्रत्येकं सञ्चिका भवति। किन्तु किमर्थम् एवम् इति चेत् अनेन सामान्यसञ्चिका इव इमानि उपकरणानि पठितुं, लेखितुं च शक्यानि। लिनक्स मध्ये सर्वाः सञ्चिकाः सम्बद्धाः भवन्ति। संक्षेपेण सर्वाः कुटुम्बं रचयन्ति वयमिव। सन्धारिकायां विद्यमानानां सञ्चिकानाम् उपसन्धारिकाणां च परस्परसम्बन्धः जन्यजनकभावसम्बन्धः इव भवति। एवं च लिनक्स इत्यस्य सञ्चिकाव्यवस्थायाः रेखावृक्षः उत्पन्नः भवति। उपरि मूलं भवति यत् फ्रंट / द्वारा निर्दिश्यते, तस्मिन् अन्याः सर्वाः सञ्चिकाः सन्धारिकाः च भवन्ति। अनेन सञ्चिकातः सन्धारिकातः वा अन्यत्र गमनं सुकरं भवति यदि वयम् उचितं मार्गं जानीमः। यदा लिनक्स प्रणाल्यां वयं कार्यं कुर्मः तदा अनेन वृक्षेण सह गच्छामः इति भाति। एकेन आदेशेन एकस्मात् स्थानात् अन्यत्र गन्तुं शक्यते। रुचिकरं भाति इदं। वयं पश्यामः एव यदा वयं लिनक्स प्रणाल्यां लॉगिन् कुर्मः तदा उत्सर्गेण वयं गृहसन्धारिकायां भवामः। अधुना Ctrl+Alt+T इत्यनेन टर्मिनल उद्घाटयामः। आदेशः एषः सर्वासु लिनक्स प्रणालीषु कार्यं न कुर्यात्, तथापि तस्य सामान्य प्रक्रिया आदावेव अन्यस्मिन् स्पोकन ट्यूटोरियल मध्ये स्पष्टीकृता अस्ति। गृहसन्धारिकां द्रष्टुम् आदेशस्य संसूचके टङ्कयतु इको स्पेस $, कैपिटल मध्ये होम HOME, एंटर नुदतु च। अनेन गृहसन्धारिकायाः मार्गनाम दृश्येत। वयम् एकस्याः सन्धारिकायाः अन्यां सन्धारिकां गन्तुं शक्नुमः, किन्तु यदा वयं कस्यांश्चित् सन्धारिकायां भवामः तदा सा सन्धारिका उद्घाटितसन्धारिका, कार्यकारिणी सन्धारिका वा इति उच्यते। अधुना अवसर्पिणीं प्रति पुनः गच्छामः।
पीडब्ल्यूडी आदेशः उद्घाटितसन्धारिकां द्रष्टुम् अस्माकं साहाय्यं करोति। पीडब्ल्यूडी इत्युक्ते प्रेजेंट वर्किंग डायरेक्टरी। संसूचके पीडब्ल्यूडी इति टङ्कयतु, एंटर नुदतु। अधुना एषा अस्माकं विद्यमाना कार्यकारिणी सन्धारिका अस्ति। वयम् एकस्याः सन्धारिकायाः अन्यां सन्धारिकां गन्तुं शक्नुमः, किन्तु कथं करणीयमिदम्? एतन्निमित्तम् अस्मत् सविधे सीडी इति आदेशः अस्ति। इष्टसन्धारिकायाः मार्गनाम्नः अनन्तरं सीडी इति आदेशः टङ्कनीयः। पुनः अस्माकं विद्यमानसन्धारिकां पश्यामः। तदर्थं संसूचके पीडब्ल्यूडी टङ्कयतु, एंटर नुदतु। अथ वयम् इदानीम् अस्यां सन्धारिकायां स्मः। अधुना वयं /usr डायरेक्टरी इत्यत्र गन्तुम् इच्छामः चेत् टङ्कयामः cd /usr। अत्र स्मरतु, लिनक्स मध्ये स्लैश इत्युक्ते फ्रंट स्लैश। एंटर नुदतु। अधुना अस्माकम् उद्घाटितसन्धारिकां पश्यामः। टङ्कयतु pwd, एंटर। आम्, वयं /usr डायरेक्टरी प्रति आगतवन्तः। अत्र एका समस्या अस्ति यत् मार्गनाम दीर्घं भवितुम् अर्हति, यतोहि एतानि निश्शेषाणि मार्गनामानि मूलसन्धारिकातः मूलसहितं सम्पूर्णं मार्गं निर्दिशति, अथवा वयं विद्यमानसन्धारिकया आरभ्यमाणानि सम्बद्धमार्गनामानि उपयोक्तुं शक्नुमः। अत्र अस्माभिः विशिष्टं चिह्नद्वयं ज्ञातव्यम्। डॉट उद्घाटितसन्धारिकां प्रदर्शयति, अपि च डॉट उद्घाटितसन्धारिकायाः पितृसन्धारिकां दर्शयति। अधुना सीडी आदेशं सविस्तरं पश्यामः। पुनः गृहसन्धारिकां गन्तुं निस्संशयं सीडी इति आदेशः उपयुज्यते। संसूचके टङ्कयतु सीडी, एंटर नुदतु। अधुना पीडब्ल्यूडी इति आदेशेन उद्घाटितसन्धारिकां परिशीलयतु। अधुना वयं गृहसन्धारिकायां प्रत्यागताः /home/gnuhata। अधुना संगीतसन्धारिकां गच्छामः। संसूचके टङ्कयतु सीडी स्पेस कैपिटल मध्ये music/ एंटर नुदतु। अधुना pwd इति आदेशेन उद्घाटितसन्धारिकां परिशीलयतु। pwd, एंटर नुदतु। पश्यतु, वयं /home/gnuhata/music मध्ये प्रत्यागताः। संगीततः पितृसन्धारिकां गच्छामः। तन्निमित्तं भवता डॉट इत्यनेन सह सीडी इति आदेशः टङ्कनीयः। संसूचके टङ्कयतु सीडी स्पेस डॉट, एंटर नुदतु। अधुना pwd इति आदेशेन अस्माकं विद्यमानसन्धारिकां परिशीलयामः। वयं पुनः /home/gnuhata मध्ये स्मः। अधुना डॉट उपयुज्य उद्घाटितसन्धारिकायाः उपसन्धारिकां गन्तुं प्रयतामहे। संसूचके टङ्कयतु सीडी स्पेस डॉट/documents कैपिटल मध्ये d/ एंटर। pwd इति टङ्कयित्वा उद्घाटितसन्धारिकां परिशीलयतु। वयं /home/gnuhata/documents इत्यत्र स्मः। Ctrl L नुदित्वा पटलं रिक्तं कुर्मः, येन स्पष्टता भवेत्। cd आदेशेन अस्माकं गृहसन्धारिकां गन्तुं टङ्कयतु cd, नुदतु, एंटर। पुनः pwd इति आदेशेन उद्घाटितसन्धारिकां परिशीलयतु। वयं /home/gnuhata इत्यत्र प्रत्यागताः। वयं कियन्ति अपि डॉट दातुं शक्नुमः, यानि सम्बद्धमार्गे स्लैश इत्यनेन भिन्नानि भवन्ति। अस्याम् अवसर्पिण्यां वयं सञ्चिकाव्यवस्थापनस्य क्रमं पश्यामः। उपरितनभागे रूट / वा अस्ति। यूजरनेम इति रूट मध्ये, होम तथैव bin इति उपसन्धारिका द्वयमस्ति। अत्र होम मध्ये gnuhata नाम्नः उपसन्धारिका अस्ति। अधुना वयं /home/gnuhata मध्ये स्मः। अधुना bin सन्धारिका कथं गन्तव्या? संसूचके टङ्कयतु cd स्पेस डॉट/bin, एंटर नुदतु। pwd इति आदेशेन उद्घाटितसन्धारिकां परिशीलयतु। वयं /bin इत्यत्र स्मः। प्रथमं डॉट /home/gnuhata तः /home प्रति अस्मान् नयति। अग्रिमं च /home तः रूट प्रति। अधुना तः रूट तः वा वयं /bin सन्धारिकायां प्रत्यागताः। cd इति आदेशेन अस्माकं गृहसन्धारिकां गच्छतु।
संधारिकां निर्मातुं mkdir आदेशम् उपयुञ्ज्महे। संधारिका निर्माणार्थं भवता आदेशः संधारिका नाम च टङ्कनीयम्। तदनु उद्घाटित संधारिकायां संधारिका निर्मिता भवेत्। टेस्टदिर् इति नाम्नः संधारिकां निर्मातुम् आदेशं टङ्कयतु mkdir स्पेस् testdir एंटर नुदतु। अनेन टेस्टदिर् संधारिका यशस्विरीत्या निर्मिता भवेत्। पश्यतु यत् संधारिका निर्माणं तत् निष्कासनं वा सञ्जातम् इति वक्तुं सूचना नास्ति। भवान् कामपि दोषसूचनां न प्राप्नोति इत्युक्ते इदं सम्पादनं यशस्वी अभवत्। वृक्षे कुत्रापि संधारिकां निर्मातुं वयं रिलेटिव एब्सोल्यूट वा मार्गनाम उपयोक्तुं शक्नुमः, किन्तु तथा कर्तुम् अनुमतिः आवश्यकी, अपि च तत् नाम्नः संधारिका आदावेव विद्यमाना स्यात्। एषा प्रक्रिया बहुविधाः संधारिकाः संधारिकाणां क्रमं च निर्मातुम् उपयोक्तुं शक्यते। टङ्कयतु mkdir स्पेस् test1 स्पेस् test2 एंटर नुदतु। अनेन विद्यमान संधारिकायां test1 तथैव test2 इति संधारिकाद्वयं निर्मितं भवति। टङ्कयतु mkdir स्पेस् test3 स्पेस् test3/test3। अनेन test3 संधारिका तथैव test3 इत्यस्य test3 इति अन्यायिका उपसंधारिका निर्मिता भवति। अथ अस्माभिः उद्घाटित संधारिकायां संधारिका चतुष्टयं निर्मितं टेस्टदिर् test1 test2 test3 च। तेषु प्रथमत्रयं रिक्तमस्ति, अन्तिमा च test3 नाम्नः उपसंधारिका समाविशति। mkdir इव rmdir अपि एकः आदेशः अस्ति यः संधारिकां निष्कासयितुम् उपयुज्यते। rmdir स्पेस् test1 इति आदेशः test1 संधारिकां यशस्विरीत्या निष्कासयति। संधारिका तदैव निष्कासयितुं शक्या यदा भवान् तस्य स्वामी भवति, यदा भवतः उद्घाटित संधारिका क्रमशः निष्कासनीय संधारिकायाः उपरि भवति, अपि च यदा संधारिका रिक्ता भवति। संसूचके टङ्कयतु cd स्पेस् test3/test3। वयमधुना संधारिकायां स्मः या test3 इत्यस्य उपसंधारिका अस्ति। rmdir स्पेस् testdir आदेशं टङ्कयित्वा टेस्टदिर् संधारिकां निष्कासयामः, एंटर नुदामः। वयं पश्यामः यत् एतत् न भवति। उद्घाटित संधारिका क्रमशः निष्कासनीय संधारिकायाः उपरि नास्ति। अतः अस्माभिः टेस्टदिर् संधारिकायाः क्रमशः उपरितना संधारिका गन्तव्या। टङ्कयतु cd स्पेस् ... एंटर। अधुना cd स्पेस् ... आदेशं टङ्कयित्वा पितृसंधारिकां गच्छतु। अधुना पुनः पूर्वतन आदेशं टङ्कयतु rmdir स्पेस् testdir एंटर नुदतु। टेस्टदिर् संधारिका उच्छिन्ना। पश्यतु यत् टेस्टदिर् संधारिका अपि रिक्ता आसीत्। बहुविध संधारिकाः संधारिकाणां क्रमः वा युगपत् निष्कासयितुं शक्यः। अतः टेस्ट3 उपसंधारिकया सह टेस्ट3 संधारिकाम् उच्छेत्तुं प्रयत्नं करोतु। संसूचके टङ्कयतु rmdir स्पेस् test3 स्पेस् test3/test3 एंटर नुदतु। पश्यतु दोषसूचना क्रियते यत् टेस्ट3 संधारिका निष्कासयितुं न शक्या यतः टेस्ट3 रिक्ता नास्ति। किन्तु एकम् अंशं भवान् विस्मर्तुं शक्नोति यत् टेस्ट3/test3 उच्छिन्ना, यतोहि सा रिक्ता आसीत्। तत् परीक्षितुं संसूचके टङ्कयतु cd स्पेस् test3 एंटर नुदतु। अधुना टङ्कयतु ls एंटर नुदतु। पश्यतु संधारिकायां किमपि नास्ति, अतः टेस्ट3 उच्छिन्ना। अथ पाठेऽस्मिन् वयं लिनक्स सञ्चिकां, संधारिकां, तयोः कार्यं च पठितवन्तः। तत् सर्वं पश्यतु, यथावत् करोतु च।
अत्र असौ पाठः समाप्यते। स्पोकेन ट्यूटोरियल् इति तल्क् तो a टीचर प्रकल्पस्य भागः यः नेशनल मिशन ओन् एजुकेशन थ्रौघ आईसीटी इत्यनेन साहाय्यीकृतः। अस्य अधिकज्ञानम् अस्मिन् सन्धाने उपलभ्यते। एतत् पाठ अनुवादकर्त्री इयं नन्दिनी आपृच्छते। भवन्तं संपर्कार्थं धन्यवादाः।